वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। एकम एकम धातुम एक, एक धातोः भिन्न रूपाणि क्रियापदानि रूपाणि भिन्न भिन्न लकारे तथा गतवर्गे दृष्टवन्तः। लट् लकारे लोट्, लट् लङ् तथा लोट् लिङ् लकारे अपि सर्वेषु सार्वधातुक लकारेषु धातोः रूपाणि कर्मणि अपि पश्यामः। अत्र अस्यां मञ्जुषायां बहूनि क्रियापदानि अथवा धातवः धातुरूपाणि लट् लकारे दत्ताः सन्ति। यदि एते धातवः अस्माभिः सम्यक् ज्ञायन्ते तर्हि सम्भाषणार्थम् अतीव प्रयोजनं भवति। धातोः धातु धातु किमर्थम् इति चेत् वाक्ये क्रियापदम् अनुसारमेव कारकाणि। यदि क्रियापदं वाक्य परिवर्तनं वाक्य अनुवादः कुत्र आरभ्यते? क्रियापदतः किं धातु कः धातुः तस्य रूपं किं क्रियापदं किं किमपि लकारे क्रियापदरूपं किम्? यदि रामः वनं गच्छति इति अस्मिन् वाक्ये कथम् अस्य वाक्यस्य अनुवादः क्रियते? प्रथमतः गच्छति इति क्रिया अस्ति। गच्छति इति अस्मिन् अर्थे कः धातुः कं धातोः रूपं किं? लट् लकारे अथवा कोऽपि लकारः भवतु। गच्छति इति गच्छति का गच्छति इति प्रश्नं
पृष्ट्वा पृष्ट्वा कारक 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 निर्णयं कृत्वा पृष्ट्वा कारक निर्णयं कृत्वा अनन्तरं कारकानुसारं विभक्तिः विभक्तिः भवति। तत् वयं जानीमः। यथा कर्तृकारकस्य प्रथमा कर्म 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 कर्मकारकस्य द्वितीया इति एतावत् कारकाणां विभक्ति विभक्तिः कारकानुसारं विभक्तिः भवति। तेन अनुवादः सुलभतया भवति। तत्तु अनुवादः सम्भाषणमपि। अतः ये धातवः सन्ति तत्र कृपया पुनः पुनः दृश्यताम्। धातोः रूपाणि अर्थः रूपाणि पुनः पुनः अभ्यासं क्रियताम्। यदा गतवर्गे चिन्तयामि किञ्चित् धातोः कश्चित् धातोः कश्चित् कस्य चित् धातोः रूपाणि लट्लकार रूप सार्वधातुकरूपाणि लट् लङ् लोट् लिङ् दृष्टवन्तः इति। गच्छति प्रथम अत्र प्रथम रो अस्ति किल, तत्र गम् धातोः रूपम् अस्ति। यथा गच्छति आगच्छति प्रत्यागच्छति अनुगच्छति अपगच्छति चिन्तयामि दृष्टवन्तः इति। अद्य सरति सरति सृ धातोः रूपम्। यथा सृ जानीमः उपसर्ग उपसर्गेण धातोः अर्थः अन्यत्र यथा उपसर्ग धात्वर्थः अन्यत्र नीयते इति एकः श्लोकः अपि अस्ति। सरति इति सरति सृ धातु तदपि गतौ अर्थे एव प्रयुज्यते। अत्र उपसर्गं प्रयुज्य अनुसरति अपसरति अपसारयति अपसारयति इति सारयति इति निजन्तरूपम्। इत्युक्ते किम् अपसारयति रिमूव् इत्यर्थे। अस्मिन् अर्थे अपसारयति अस्य क्रियापदस्य प्रयोगः भवति। अपसारयति अर्पयति तत्तु अन्य धातुः। इदानीं सरति इति अत्र सृ धातोः रूपं लट्लकाररूपं। ततः आरभ्य अकाररूपं पश्यामः। इदानीं गणेश महोदय भवान् सरति धातुः सृ धातोः लट्लकाररूपं सरति। कथं ज्ञातुं शक्यते कः धातुः इति क्रियापदं दृष्ट्वा? सरति मया उक्तं सृ धातुः इति। यदि लट्लकारः अस्ति मया न उक्तं चेत् कथं ज्ञातुं शक्यते धातुः सृ धातुः इति? सरति इति क्रियापदम् अस्ति। तेन तेन कः धातुः इति कथं ज्ञातुं शक्यते? कोऽपि? फ्रॉम मेमरी। Rikara becomes R. सम्यक् उक्तवती। ऋकारस्य अर् आदेशः भवति। कदा भवति? कः किं निमित्तं केन भवति? प्रत्यय सार्वधातुक प्रत्यय। सम्यक् वदतु। सार्वधातुक प्रत्यय इत्युक्ते किम्? सृ धातोः रूपं सृ इति तत्र ऋकारस्य सर् आदेश। सृ प्लस शप् प्लस ति तेन किमर्थं शप्? किमर्थं शप्? श अपि भवितुम् अर्हति। श अथवा शन् आश्ना अथवा उ। शप् इति भुवादिगणस्य विकरण। तदेव मम प्रश्नः। कथं ज्ञातुं शक्यते भुवादि गणे एषः धातुः वर्तते इति? चतुर्थगणस्य गणविकरणः शन्। तेन यकार या भवति, तत् यकार या भवति किल। यथा दीव्यति, सीव्यति,
सिद्ध्यति क्रुध्यति तत्र क्रियापदे या भवति किल आम् महोदय। पंचमगणस्य विकरणः श्नु तत्र नु भवति नु अथवा नु प्लस तिप् इति प्रथम पुरुष एकवचन प्रत्यय तिप् भवति चेत् तत्र नु तस्य नो भवति यथा शक्नोति आप्नोति चिनोति इति रूपाणि किल महोदय गणेश महोदय पंचम अंश यदि षष्टम गण धातुः चेत् तर्हि श भवति श इति तत्र यथा लिप् धातु लिप् प्लस् श प्लस् ति लिखति एव न तु लेखति किमर्थं लेखति न भवति सार्वधातुक अपिट् प्रत्ययः अतः अङ्गकार्यं न भवति धातुः अत्र तु सृ धातुः तस्य अङ्गकार्यं सृ इति ऋकारस्य स्थाने अर् आदेशः भवति कदा भवति यदि गणविकरण सार्वधातुकम् और आर्धधातुकं भवतु तत्रापि सार्वधातुके प्रत्यये परे तत्र सार्वधातुकस्य पित्वम् आवश्यकं तर्हि तदा एव भवति गुण अङ्गकार्यः गुण अङ्गकार्यं तेन एव सृ इति रूपस्य सर् भवति एतावत् ज्ञातुं शक्यते सृ धातुः न तु दिवादिगणस्य न तु स्वादिगणस्य न तु रुदादिगणस्य सप्तमी रुदादिगणस्य अपि न भवितुम् अर्हति किमर्थं तत्र तु श्नम् इति धातोः अन्ते एव भवति आगमवत् आदेश आगमवत् प्रत्ययः भवति अतः तदपि न भवितुम् अर्हति तनादिगण अष्टमगण तदपि न किमर्थं तत्र तु उ इति गणविकरणः अतः रूपे उकारः भवति अथवा उकारस्य अथवा उकारस्य अपि गुणः भवति ओ इति भवति अत्र नास्ति उकारः अपि नास्ति ओकारः अपि नास्ति किल अतः तनादिगण धातुः अपि न भवति नवमगण तत्र तु श्ना भवति न इति रूपत्र यथा जानाति गृह्णाति इति अत्र न अपि नास्ति चुरादिगणस्य तु तत्र निच् योजयित्वा रूपाणि तु अन्यं भवति चोरयति यथा कथयति गणयति अतः अत्र प्रथमगणः एव भवति इति एषः धातुः स्वधातुः तस्मिन् गणे वर्तते सुलभतया ज्ञातुं शक्यते प्रथमगणे एव न तु अन्यगणेषु भवितुं न अर्हति प्रथमगणे एव इति ज्ञातुं धातोः क्रियापदरूपं दृष्ट्वा एव वक्तुं शक्यते सरति इति किल सर् इति कोऽपि धातुः नास्ति सर् इति धातुः नास्ति सृ एव अस्ति अतः सरति किल अन्य प्रश्नः अपि कथं ज्ञातुं शक्यते किमर्थं सृ धातुः यथा ह्यः अपि दृष्टवन्तः किमर्थम् आत्मनेपदी न भवति धातुरूपं दृष्ट्वा वक्तुं शक्यते किमर्थं सरते रूपं नास्ति औपदेशिकधातोः अनुदात्त इति संज्ञा न भवति अत्र अतः आत्मनेपदी न भवति आत्मनेपदी यदि औपदेशिक धातौ अनुदात स्वर इत् वर्णः अस्ति अथवा ङित् नकार इत् रूपेण वर्तते तर्हि सः धातुः आत्मनेपदी भवति अतः सृ इति अत्र सरति इति रूपम् अस्ति तेन एतत् ज्ञातुं शक्यते धातोः
इत् वर्णः न तु अनुदातः न तु ङित् अपि इति धातुः न तु ङित् धातुः। अतः धातोः स्वरः स्वरितः अथवा उदात्तः भवति भवितुम् अर्हति इति ज्ञातुं शक्यते। तत्रापि न तु ङित् धातुः। किमर्थं? यदि ङित् भवति चेत् तर्हि उभयपदी भवति, किन्तु सरते इति रूपं नास्ति, वयं जानीमः सरते। अतः धातुः स्वरितः एव, क्षम्यताम्, उदात्तः एव, न तु ङित्। अत्र धातोः धातौ धातौ अनुदात्त इत् वर्णः एव अस्ति, स्वरः एव अस्ति, स्वरवर्णः, स्वरः बबल्। अनुदात्त इत् अचः अच् वर्णः एव अस्ति, तस्य स्वरः उदात्तः एव भवितुम् अर्हति, न तु अनुदातः अथवा स्वरितः। एतदपि ज्ञातुं शक्यते। स्वरज्ञानं भवति, न तु परस्मैपदी वा आत्मनेपदी इति। उदात्तत्वात् परस्मैपदी भवति। अनुदात्तः चेत् आत्मनेपदी, ङित् चेत् आत्मनेपदी, ङित् चेत् उभयपदी, स्वरितः अथवा उदात्तः चेत् तत् स्वरितः चेदपि उभयपदी भवितुम् अर्हति, उदात्तः चेत् परस्मैपदी एव। अतः अत्र यदि अहमपि न जानामि धातोः औपदेशिकरूपं किम् इति, चिन्तयामि सृ एव इति रूपं धातोः रूपं सृ एव। तत्र उदात्तः धातोः इत् वर्णस्य अचः स्वरः तु उदात्तः एव इति उदात्तः एव भवितुम् अर्हति। अतः परस्मैपदी इति। यद्यपि अन्यविषयः अपि अस्ति, यदि धातौ कोऽपि इत् वर्णः नास्ति तथापि उदात्तः इत् वर्णः अस्ति इति ज्ञातव्यम्। यथा अत्र पश्यतु, कृपया पश्यतु, धातुः अस्ति सृ धातु, सृ गतौ इति भवादिगणे वर्तते, जुगोत्यादिगणे अपि वर्तते, किन्तु भवादिगणे धातुरूपम् एव अत्र वर्तते। अत्र सृ वदतु, कति अचः अच् वर्णः अस्ति धातौ? एकः एव, सु प्लस् ऋ। ऋकारः एव अस्ति किल, तत्तु इत् वर्णः वा? इत् वर्णः वा? न। यदि इत् वर्णः चेत् किं भवति? केवलं सकारः एव भवति, तत् न अर्हति किल। धातु एकः अच् अथवा एकः अथवा अधिकम् अच् वर्णः भवति किल। प्रायः धातवः एकाच् धातवः भवन्ति। तत्रापि अनेकाच् धातवः सन्ति, किन्तु तत्तु 10 अधिक नास्ति इति चिन्तयामि। अतः एकाच् धातुः एव, एकाच् धातुः इत्युक्ते धातौ एकः एव अच् अस्ति इति। तत्तु अत्र इत् वर्णः भवितुम् अर्हति, अतः तस्य लोपः न भवति। अतः लोपः न भवति, अतः सृ एव। अत्र इत् वर्णः नास्ति। यदि धातौ उदात्त इत् वर्णः अस्ति, अथवा यदि धातु उदात्तः इत् वर्णः अस्ति तर्हि धातुः परस्मैपदी भवति। यदि धातौ उदात्त इत् वर्णः अस्ति तर्हि धातुः परस्मैपदी। अत्र उदात्त इत् नास्ति, किन्तु उदात्त इत् अस्ति इति किं करणीयम् इति भावना अत्र कल्पनीयमेव, न तु अस्ति अत्र। किन्तु किमर्थम् एतावत्? अनुदात्त इत् अस्ति चेत् आत्मनेपदी, स्वरित इत् अस्ति चेत् उभयपदी, ङित् अस्ति चेत् आत्मनेपदी, ङित् अस्ति चेत् परस्मैपदी। किन्तु अत्र अनुदात्त इत् नास्ति, स्वरित इत् अपि नास्ति। अतः उदात्त इत् एव इति कल्पयित्वा
धातुः परस्मैपदी भवति इति ज्ञातव्यम्। यद्यपि इत् वर्णः नास्ति तथापि तदेव धातुपाठे अस्माभिः दृष्टं भू सत्तायां तत्र प्रथमगणे प्रथमधातु तत्र उदात्त उदात्तः उदात्तेतत् इति दत्तः अस्ति। तदपि पश्यतु अत्र अस्माभिः गतवर्गे अथवा गतवर्गे अथवा पूर्वं दृष्टवन्तः। धातुपाठे पश्यतु, धातुपाठे प्रथमगणे प्रथमधातुः किमस्ति? भूसत्तायां भू इति गणेश महोदय पश्यतु, भूसत्तायाम् अस्ति किल? वादिगणस्य प्रथमधातुः भूसत्तायाम्। आम् जि। किम् उक्तं पुनः अनन्तरं नंबर 2 उदात्त उदात्तेत्। अत्र न दृश्यते महोदय स्क्रीन् मध्ये। स्क्रीन्। ओ स्क्रीन् न दृश्यते, क्षम्यताम्। भूसत्तायाम् अस्ति किल? आम् आम् जि। भू इति उकारस्य स्वरः उदात्तः, उदात्तस्वरः। तत् न इत्वर्णः। अत्र इत्वर्णः नास्ति, अच् इत् नास्ति, किन्तु अत्र दत्तः किं दत्तः? उदात्तेत्। यद्यपि इत्वर्णः नास्ति तथापि भू इति परस्मैपदी इति वयं जानीमः। अतः उदात्त इत् अस्ति इति कल्पनीय। अतः उदात्तेत् इति। किन्तु एध अत्र एध ध इति अत्र इत् वर्णः अस्ति, तस्य स्वरः अनुदात्तः। अतः आत्मनेपदी धातु। आत्मनेपदी। सम्यक्। इदानीं सरति गणेश महोदय भवान्। अतः सृ धातुः परस्मैपदी प्रथमगणे वर्तते इति ज्ञातुं शक्यते। सृ धातुः एतावत् अन्य धातोः अपि निर्णयं करणीयं। निर्णयः भवति कथं कुत्र वर्तते, परस्मैपदी वा आत्मनेपदी वा इति। भवान् लट् लकारे वदतु। लट् लकार अस्ति भवति भवतः भवन्ति। न सरति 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 सरतः सरन्ति सरसि सरतः सरथ सरामि सरावः सरामः लट् लकारे। लङ् लकारे अनु सरति एव सरति सरति रूपमेव। असरत् असरताम् असरन् असरवः असरः असरः असरतम् असरत असरम् असराव असराम। लोट् लकारे सरतु सरतां सरन्तु सर सरतं सरत सरानि सराव सराम। लिङ् लकारे सरेत् सरेतां सरेयुः सरेः सरेतं सरेत सरेयं सरेव सरेम। धातोः कर्मणि रूपं जानाति वा? सरति सृ धातुः सृजते न ऋकारान्तस्य किं भवति? अस्माभिः कर्मणि प्रयोगे दृष्टवन्तः। सृ धातोः स्थाने ऋकारस्य स्थाने रि आदेशः भवति, श्रियते इति रूपं। श्रियते श्रियते श्रियेते श्रियन्ते श्रियन्ते श्रियसे श्रियेते। अत्र कर्मणि प्रयोग नियमाः पूर्वं अस्माभिः दृष्टः एव किल? आम्। अत्र पश्यतु, यद्यपि
धातु एंडिंग इन ऋकार ऋकारान्तस्य किं भवति कर्मणि प्रयोगे अत्र कर्मणि प्रयोगे वयं जानीमः यत् प्रत्ययः भवति कर्मणि सार्वधातुके यक् इति सूत्रमस्ति तेन किं भवति ऋकारस्य ऋकारान्तस्य स्थाने रि आदेशः भवति एतदेव सूत्रं ऋङ्क्षक् यङ् लिङ्क्षु इति सूत्रेण असार्वधातुके इ प्रत्यये इ परे अङ्गस्य ऋतः ऋतः इत्युक्ते ऋकारान्तस्य धातोः अन्तिमवर्णस्य ऋकारस्य स्थाने रि आदेशः ऋङ् इति अत्र रि ऋङ् इति किं ऋङ् इत्युक्ते एकस्मिन् स्थाने एव अन्तिमस्थाने ऋङ् इति ङित्वात् कुत्र न तु सर्वस्य स्थाने अतः ऋकारस्य स्थाने रि आदेशः भवति रि आदेशं कृत्वा यथा कृ धातोः कर्मणि रूपं क्रियते सृ धातोः कर्मणि रूपं क्रियते मृ धातोः रूपं म्रियते एतत्तु म्रियते इति रूपं तु अत्र कर्मणि तथा कर्तरि समाने एव भवति किमर्थं तत् एत मृ धातुः द्विवादिगणे वर्तते अतः धातोः रूपं समानं भवति वाक्यं दृष्ट्वा अथवा वाक्यं दृष्ट्वा एव वक्तव्यं तत्र कर्मणि वा कर्तरि वा इति दृधातोः रूपं ध्रियते भृधातोः रूपं ध्रियते सृधातोः रूपं स्वीयते किन्तु स्मृधातोः रूपं स्मर्यते किमर्थं स्मर्यते अत्र ऋकारस्य पूर्वं किम् अस्ति संयुक्त व्यञ्जनम् अस्ति यदि संयुक्त व्यञ्जनः पूर्वम् अस्ति तर्हि ऋकारस्य स्थाने अर् आदेशः भवति गुणः गुणः इत्युक्ते ऋकारस्य गुणः भवति इत्यर्थः गुणः गुणः अर्ति अर्ति इत्युक्ते ऋकारस्य संयोगाद्योः यदि पूर्ववर्णः संयोगः अस्ति तर्हि ऋकारस्य गुणः भवति गुणं कृत्वा अर् भवति स्मर्यते तदेव ऋकारस्य अर्यते स्त्री तस्य रूपं स्तर्यते इति अतः अत्र ऋकारान्तत्वा धातोः कर्मणि रूपं लट्लकारे श्रियते श्रियेते श्रियन्ते गणेश महोदय लङ्लकारे लङ् लकारे असरति श्री श्रियते। अट्टगमः भवति श्रियते। श्री न तु श्रियते श्रियत लङ्लकार रूपं त इताम् अन्त आत्मनेपदी आत्मनेपद प्रत्ययः सकाराताम् अन् परस्मैपद प्रत्ययः आत्मनेपद प्रत्ययः ता इताम् अन्त अश्रियत अश्रियत अश्रियेताम् अश्रियन्त सम्यक् अश्रियन्त अश्रियताः अश्रियेताम् अश्रियध्वम् अश्रिये अश्रियावहि अश्रियामहि सम्यक् लोट्लकारे लोट्लकाले श्रियतु श्रियतां श्रियन्तु न तत्तु श्रियते श्रियतु इति न अस्ति सरतु अस्ति श्रियतु अस्ति वा आत्मनेपदी एव तो आत्मनि एव लङ् लकारे लोट्लकारे आत्मनेपदी लोट् लकारे यथा श्रियतां श्रियेतां श्रियन्ताम् श्रियस्व श्रियेथां श्रियध्वं श्रियै श्रियावहै श्रियामहै लोट् लकार अस्ति लिङ्गकार लिङ्लकार श्रियेत श्रियेयाथां श्रियेथ श्रियेत श्रियेयातां श्रियेरन् श्रियेथाः श्रियेयाथां श्रियेध्वं श्रियेय श्रियेवहि श्रियेमहि सम्यक् अत्र सुधातोः निष्ठाप्रत्ययान्तरूपं
सृ प्लस त अथवा तवतु सृ धातुः श्रुत नहीं सृ धातुः अनिट् धातुः अनिट्वात् इटागमनः भवति श्रुतः अथवा श्रुतवत् श्रुतवत् इति श्रुतवान् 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 श्रुतवन्तः श्रुतवन्तः अथवा श्रुतवती श्रुतवत्यो श्रुतवत्यः अथवा नपुंसकलिङ्गे श्रुतवत् श्रुतवती श्रुतवन्ती जगत् शब्दवत् तारूपं श्रुतः श्रुतौ श्रुताः सृ प्लस ता प्रत्ययः श्रुतः स्त्रीलिङ्गे श्रुता नपुंसकलिङ्गे श्रुतम् इति उक्तवान् अंश पार्वती जी अनुसरति भवति लट् लङ् लोट् लिङ् कर्तरि कर्तरि अनुसरति लट् लकारे अनुसरति अनुसरतः अनुसरन्ति अनुसरसि अनुसरतः अनुसरथ अनुसरामि अनुसराव अनुसराम अनुसरावः अनुसरामः लङ् लकारे असरत् अनुसरत् न न न अनु इति उपसर्गः अन्वसरत् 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 अन्वसरताम् लङ् लकारे कृपया एतत् स्मरणीयं उपसर्गः कदा भवति लङ् लकाररूपं धातोः लङ् लकाररूपं रूपात् अनन्तरमेव उपसर्गस्य योजना भवति तत् पूर्वम् अनु प्लस अट् भवति असरत् अनु प्लस असरत् एव अन्वसरत् भवति अन्वसरत् अन्वसरताम् अन्वसरन् अन्वसरः अन्वसरतम् अन्वसरत अन्वसरम् अन्वसराव अन्वसराम लोट् लकारे अनुसरत् अनुसरतु अनुसरताम् अनुसरन्तु अनुसर अनुसरतम् अनुसरत अनुसरानि अनुसराव अनुसराम विधिलिङ् लकारे अनुसरेत् अनुसरेताम् अनुसरेयुः अनुसरेः अनुसरेतम् अनुसरेत अनुसरेयम् अनुसरेव अनुसरेम कर्तरि कर्मणि कर्मणि यथा उक्तं गणेश महोदय तथा एव श्रूयते अनुस्रियते लट् लकारे भवती दृष्ट्वा वदति किं फार्मेट् फार्मेट् अस्ति महोदय नो चेत् बहु कष्टम् अस्ति लट् लकारे कर्तरि चिन्ता नास्ति किन्तु कर्मणि मध्ये बहु कष्टम् अस्ति कोऽपि तत्र क्लिष्टः नास्ति किमिति चेत् धातोः कर्मणि रूपं श्री भवति श्री अनन्तरं यते एते यन्ते यते एते यन्ते यसे एते यद्वे तदपि प्रयत्नं करोमि अनुस्रियते लट् लकार मध्ये कर्मणि प्रयोग अनुस्रियते अनुस्रियेते अनुस्रियन्ते अनुस्रिये अनुस्रियेथे अनुस्रिये न तु मध्यमपुरुष एकवचनम् अनुस्रियसे श्रीयसे अनुस्रियसे अनुस्रियेथे अनुस्रियध्वे अनुस्रिये अनुस्रियावहे अनुस्रियामहे लङ् लकारे अपठ्येत अपठ्येताम् अपठ्येरन् लैक् दट् अपठ्यन्त अनुश्री ओ अन्वश्रीयत अन्वश्रीयेताम् अन्वश्रीयन्त मध्यमपुरुषे
श्रियथाः अपट्येताम् एताम् अपट्येथाम्. So श्रियेथाम्, अन्वश्रियेध्वम्, then यद्वम् अन्वश्रियध्वम्, then apatye, then अन्वश्रिये, अन्वश्रियावहि, अन्वश्रियामहि. Then लोट्लकारे अनुश्रियताम्, अनुश्रियेताम्, अनुश्रियन्ताम्, then अनुश्रियस्व, अनुश्रियेथाम्, then अनुश्रियध्वम्, अनुश्रियै, अनुश्रियावहै, अनुश्रियामहै. Then लिङ्लकार मध्ये पठ्येत, पठ्येताम्, पठ्ये याताम्, पठ्येरन्, अनुश्रियेत, अनुश्रियेताम्, अनुश्रिये याताम्, अनुश्रिये याताम्, अनुश्रियेरन्, अनुश्रियेथाः, अनुश्रिये याथाम्, अनुश्रियेध्वम्, then अनुश्रियेय, अनुश्रियेवहि, अनुश्रियेमहि, अनुश्रियेमहि. कठिनमस्ति किम्? क्षम्यताम्. कठिनमस्ति वा? अनुसरति प्लस् क्त, अनुसरति न तत्, अनुसृ प्लस् त, अनुसृ प्लस् क्त, अनुसृतः पुल्लिङ्गे, अनुसृतः, अनुसृतः, तव तु अनुसृतवान्, अनुसृतवती, अनुसृतवत्. अपसरति, अपसरति इत्युक्ते किं? यथा अपगच्छति तद्वदेव अपसरणम्, अपसरति. To step out, to go away, to move away, to walk away, step out. Apasarati. Yeah. Sushila ji. Yes. अपसरति, अपसरतः, अपसरन्ति, अपसरसि, अपसरतः, अपसरथ, अपसरामि, अपसरावः, अपसरामः. अपासरति, अपसरत्, अपासरत्, अपासरताम्, अपासरन्, अपासरः, अपासर सरतम्, अपासरम्, अपासरतम्, अपासरत, अपासरम्, अपासराव, अपासर, अपासराम, अपासरेत्, अपसरतु, ओके, लोट. अला सरेत्, अला अपसरेत्, अपसरत्, लोट लकार, लंग लकार अनन्तरं लोट. अपसरतु, अपसरताम्, अपसरतु, अपसरताम्, अपसरन्तु, अपसर, अपसरतम्, अपसरत, अपसर, अपसराणि, अपसराव, अपसराम. चिन्तयामि अपसर पदं मनीषा पञ्चके अस्ति. तत्र कल्पनारूपे एव वर्तते तत्र कथा. यदि तत्र चाण्डालः यदा मार्गे आगच्छति तदा आचार्य वदति अपसर अपसर इति किल. अपसर, मूव अवे फ्रॉम द पाथ इति. मनीषा पञ्चके अस्ति. वदतु लिङ्ग् लकारे. लिङ्ग् अपसरेत्, अपसरेताम्,
अपसरेयुः अपसरेः अपसरेतम् अपसरेत अपसरेयम् अपसरेव अपसरेम अप अपश्रियते श्रीयते न तु श्रीयते अपश्रीयते अपश्रियते अपश्रियेते अपश्रियन्ते अपश्रियसे अपश्रियेथे अपश्रियध्वे अपश्रिये अपश्रियावहे अपश्रियामहे अप अपास श्रियत अपाश्रियत अपाश्रियेताम् अपाश्रियन्त अपाश्रियेथाः अपाश्रियेथाम् अपाश्रियेथ अपाश्रियेध्वम् अपश्रीयद्वम् न तु श्रीयद्वम् अपश्रीयद्वम् अपश्रियध्वम् अपाश्रिये अपाश्रियावहे वहि वहि अपाश्रिये अपश्रियावहि अपाश्रियावहि अपाश्रियामहि अपाश्रिय अपश्री अपश्रियताम् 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 अपश्रियेताम् अपश्रियन्त अपश्रियस्व श्रियेथाम् अपश्रियध्वम् अपश्रियै श्रियावहै अपश्रियामहै लिंग अपश्रियेत् अपश्रिये एत एयाताम् अपश्रियेत अपश्रियेत अपश्रियेत् अपश्रियेयाताम् अपश्रियेरन् अपश्रियेथाः अपश्रियेयाथाम् अपश्रियेध्वम् अपश्रियेय अपश्रियेवहि अपश्रियेमहि yes श्रुतवान् अपश्रुतः अपश्रुतः अन्य प्रत्यय रूपाणि अपि वक्तुं शक्यते किन्तु तद् अत्र नावश्यकम् अनन्तरं पश्यामः यथा त्वा अथवा तृच् इति अन्य रूपाणि इदानीं किञ्चित् इदानीं पाठं पश्यामः अस्मिन् पुस्तके 11 पाठः कस्य अत्र क्रियापदं रूपाणि अभ्यासं कृत्वा एव तस्मिन् तत्र रूप ज्ञानम् अथवा तत् सरलतया भवति तस्य विना प्रयत्नेन वाक्ये प्रयोगं कर्तुं शक्यते अभ्यासेनैव भवति बहवः धातवः सन्ति अभ्यासं कुर्मः तर्हि सुलभं भवति यदि वाक्ये कोऽपि किमपि क्रियापदस्य रूपं किमपि भवतु कर्मणि वा कर्तरि वा वक्तुं शक्यते प्रयत्नं कृत्वा एव भवति कर्मणि अपि तस्य अभ्यासं कृपया कुर्वन्तु तत्र निष्ठारूपम् अपि किमर्थं निष्ठारूपं तस्य रूपं सुलभं भवति किन्तु निष्ठा प्रत्यये एकः एव विषयः अस्ति इट्टागमः भवति वा न भवति इति
यत् ज्ञानमस्ति चेत् तस्य रूपम् अपि सुलभं भवति। सम्यक्। अत्र इदानीम् एकादशपाठः क्षम्यतां वा? वदतु। अर्पयति सृजातस्य रूप वा? न तु सृधातोः रूपं, अर्पयति। तत्र ऋ धातोः निजन्तरूपम् अर्पयति। ऋ इति धातुः अस्ति किल, ऋ धातु। यथा अत्र पश्यतु, स्क्रीन् पश्यति किम्? स्क्रीन् आमाम्। ऋ अस्ति किल, ऋ। ऋ धातोः लट् कर्तरी रूपं यथा अन्यन्तरूपं न तु निजन्तरूपं दृच्छति भवति। यथा ऋ कुत्र अस्ति चिन्तयामि, ऋ गतौ, ऋ इति धातोः अर्थः गतौ इति चिन्तयामि। धातुः भुवादिगणे वर्तते, ऋ प्लस् शप् प्लस् तिप्। भवान् वदतु रूपं किं? ऋ प्लस् शप् प्लस् तिप् अर्पति। न तु अर्पति। अत्र शप् इति षित् प्रत्यये परे ऋ धातोः ऋच् इति रूपं भवति। अतः ऋच् आदेशं कृत्वा अनन्तरमेव अङ्गकार्यं करणीयम्। अत्र एक सूत्रम् अस्ति किल, यथा पा धातोः पिब्, ग्रा धातोः जिग्र, दृश् धातोः स्थाने पश्य इति आदेशः, पा ग्राम स्मा इति एकं दीर्घं सूत्रं दृष्टवन्तः किल महोदय, स्मर्यते किम्? न स्मरामि। पादधातोः पिब् रूप इति आदेशः, दृश् धातोः पश्य इति तत्र अस्ति। ऋ धातोः, कृपया अष्टाध्यायी एकनिमिषम्, यदि सूत्रं दर्शयामि तत्र ज्ञातुं शक्यते, तत्र स्मरणं भवति कुत्र कः इति। तत्र सेवन्त् चिन्तयामि, सप्तम अध्याये वर्तते। सप्तम अध्याये पाग्रास्मा इति सूत्रं कुत्र अस्ति? तत्तु सप्तम अध्याये अस्ति। 7 अत्र पश्यतु, 7378 पाग्रास्माद्मा स्थां नादान् अस्ति किल, दृश् पश्यति वा? अहं पश्यामि। अर्ति इति अत्र ऋकारस्य ऋकारः। अनन्तरं सर्ति शद् सदा शद्र धातु सदृ धातु इति एतेषां स्थाने पा धातोः स्थाने पिब् आदेशः भवति, ग्रा धातोः स्थाने जिग्र आदेशः भवति, द्वा धातोः स्थाने दमः आदेशः भवति। यथा दमति, शङ्कान् दद्मौ इति प्रथम अध्याये वर्तते गीतायां। सा धातोः स्थाने तिष्ठादि तद्वत् अर्ति अस्ति किल, तत्र पश्यतु ऋच्छ अस्ति, ऋच् तस्य आदेशः भवति। कदा भवति? चिति प्रत्यये भवति। यदि चित् प्रत्ययः परः भवति तर्हि कुत्र अस्ति चित् इति, तत्तु अनुवृत्तिरूपेण अत्र आगच्छति। चिति इति अत्र अस्ति 375। चिति प्रत्यये परे, चिति प्रत्यये परे ऋ धातोः ऋच् आदेशः भवति। ऋच् आदेशं कृत्वा अत्र अङ्गकार्यं भवति वा, अर् भवति वा? न भवति। किमर्थं न भवति? अन्तिमवर्णः तु व्यञ्जनम्, उपधा अपि व्यञ्जनमेव। अङ्गकार्यं भवति वा? न भवति। अतः रूपं ऋच्छति। ऋच्छति इत्युक्ते किं? गच्छति इति अर्थः। सः ऋच्छति, ऋच्छति एव अस्ति। ऋ धातोः लट् रूपम्। अत्र अर्पयति अस्ति। कथम् अर्पयति? पश्यतु, ऋ धातोः निजन्तरूपं ऋ प्लस् निच्, ऋ प्लस् निच् वदतु। ऋ प्लस् निच् रियति। रियति। कथं रियति? यदि निच् प्रत्ययः भवति तर्हि किं भवति धातोः? नित्वात् अङ्गस्य कोऽपि वदतु।
सर्वं वयं जानीमः गुण अस्माभिः गुण दृष्टं भवति वा हा? गुण भवति वा अर् कथं गुणः भवति नित्वात् यदि नित् अस्ति चेत् नित् प्रत्ययः भवति चेत् तर्हि अङ्गस्य इगन्तस्य अङ्गस्य वृद्धिः भवति न तु गुणः यत् वृद्धिः भवति किल अचोङ्गिति इति सूत्रेण वृद्धिः भवति किन्तु अत्र यदि वृद्धिः भवति तर्हि रूपम् आर् भवति तत्तु अनिष्टरूपम् अतः न तु आर् अत्र नित् प्रत्यये परे एतदपि दृष्टम् अस्माभिः निजन्त प्रकरणे निष्प्रत्यये परे ऋकारान्तस्य पुक् आगमः भवति अत्र पुक् पुक् आगमं कृत्वा अत्र इदानीं ऋकारस्य उपदा उपदा तस्य ऋकारः पूर्वम् अन्तिमे वर्तते अत्र पुक् आगमं कृत्वा तत् उपदारूपेण वर्तते उपदारूपेण वर्तते किल अतः नित् प्रत्यये परे गुणः एव भवति गुणादेशं कृत्वा अर्प् अर्प् प्लस् निच् निच् इति तत्र इत् प्रत्यय इत् वर्णानां लोपं कृत्वा इकारः एव भवति अर्पि अर्प् प्लस् इ अर्पि इदानीं धातुः नूतनधातुः अर्पि अर्पि इति धातोः लट्लकाररूपम् अर्पि प्लस् शप् प्लस् टिप् अर्पि इति इगन्त अस्ति अन्ते इगन्तवर्णः तस्य गुणादेशं कृत्वा अर्पे अनन्तरं सन्धिं कृत्वा अर्पै इकार प्लस् अ अर्पय अर्पयति इति रूपम् ऑफरिंग अर्पयति इति निगन्त रूपं ऋधातोः अवगम्यते आंशः क्षम्यतां महोदय एक्चुअली वृद्धिः भवेताम् अत्र गुणः कथं भवति इति वृद्धिः यदि अन्तिमवर्णे अन्तिमवर्णः अच् अस्ति तर्हि वृद्धिः भवति किन्तु अत्र ऋकारः न तु अन्तिमे वर्तते उपदायाम् उपदारूपेण वर्तते अतः गुणः एव भवति किल अस्तु इदानीम् अवगतम् अतः एव अर्प् इति अत्र प्रकारः इति पुक् आगमः तत् पुक् आगमः कथं भवति कृपया पश्यतु तदपि अस्ति 7-2 अत्र अर्ति ह्री भ्ली ह्री क्ष्णो ईक्ष्मा यातां पुक् नौ अर्ति इति ऋकारः धातुः नौ नौ इति नित् प्रत्यये परे किं भवति पुक् भवति पुक् आगमः भवति भवन्तः सर्वे सर्वं विस्मृतवन्तः निजन्तरूपं अस्माभिः सम्यक् पूर्वं सरल विस्तारेण दृष्टवन्तः दृष्टम् अस्माभिः कापि समस्या नास्ति पुनः एकवारं पश्यामः यदि समयः अस्ति चेत् पुनः एकवारं पाठयामि अत्र पश्यतु गणेश महोदय अर्ति नौ नित् प्रत्यय किन्तु एतत् ज्ञातव्यं गणेश महोदय अंगकार्यं यदि प्रत्ययः आदधातुक प्रत्यय परे आदधातुकं वा सार्वधातुकं वा किं भवति अङ्गस्य वदतु अङ्गस्य इकन्तस्य गुणः भवति किल उपदायाः यदि उपदा रस्वैक उपदायाः अस्ति चेत् वृद्धिः भवति न न न रस्व उगन्तलघु रस्व इक् उपदायाः यदि अन्ते इक् वर्णः अस्ति तर्हि गुणः भवति अन्ते इक् वर्णः नास्ति अन्ते इक् वर्णः नास्ति चेत् तर्हि अन्ते अन्ते इक् वर्णः नास्ति चेत् द्रष्टव्यम् उपदावर्णः कः इति यदि उपदावर्णः रस्व इक् अस्ति तर्हि गुणः भवति प्रथमम् एतद् द्रष्टव्यम् इक् वर्णः अस्ति वा अन्ते नो चेत् उपदा वर्णः कः इति यदि उपदा वर्णः रस्वैक् वर्णः अस्ति तर्हि गुणः भवति इगन्तस्य अथवा रस्वैक् पदायाः किल कदा सार्वधातुके आर्धधातुके प्रत्यये परे
यदि सार्वधातुकम् अपि भवति तर्हि अङ्गकारे न भवति। किमर्थं न भवति? तत्तु ङित्वद् भवति, अतः अङ्गकारे न भवति। एतत्तु सामान्य नियमः, एषः सामान्य नियमः। किन्तु यदि नित् प्रत्यये नित् प्रत्यये परे तत्र किं भवति? तत्र अच् अन्तिमे अच् वर्णः, अच् अन्तस्य धातोः, यदि धातोः अन्तिमवर्णः अच् वबल् अस्ति तर्हि वृद्धिः भवति। रस्व यदि अन्ते अच् वर्णः नास्ति, अत्र इदानीं पश्यतु, तत्र उपधावर्णः कः इति। उपधावर्णः रस्वैक् वर्णः भवति तर्हि गुणः भवति। यदि उपधावर्णः न तु रस्व इक् वर्णः किन्तु अकारः एव, रस्व अकारः, तत्रापि वृद्धिः भवति। रस्व अकारस्य किं भवति? वृद्धिः। नित् प्रत्यये परे नित् अथवा नित् प्रत्यये परे एषः नियमः ज्ञातव्यम्। कृपया सम्यक् ज्ञातव्यं, स्मरणीयं, सर्वदा स्मरणीयम् एतत्। नित् ङित् प्रत्यये परे अजन्त धातोः वृद्धिः रस्व यदि धातोः अन्ते अच्वर्णः अस्ति तर्हि वृद्धिः भवति। नो चेत् दृश्यतां रस्व उपधा वर्णः कः इति। यदि उपधा वर्णः रस्वकारः तर्हि वृद्धिः भवति। यदि उपधा वर्णः तु अकारः रस्वकारः किन्तु इक् वर्णः तर्हि गुणः भवति। एषः तु विशेष नियमः निति ङित् प्रत्यये परे। सामान्य नियमः तु सार्वधातुक आर्धातुके प्रत्यये परे इगन्तस्य गुणः रस्व इक् पदायाः गुणः एव भवति, न तु वृद्धिः। इगन्तस्य गुणः रस्व इक् पदायाः गुणः। इगन्तस्य गुणः, यदि इगन्तः नास्ति तर्हि रस्व इक् पदाय गुणः। यदि रस्व इक् नास्ति तर्हि किमपि न भवति, अङ्गकारे न भवति। नित् ङिति प्रत्यये परे एषः एव नियमः। सामान्य नियमः तु रस्व इक् पदायाः गुणः इगन्तस्य गुणः इति। अत्र ऋकाररूपं ऋधातोः रूपमेव अर्पयति। तत्र ऋ प्लस् शप् प्लस् तिप्, अत्र ऋकारस्य आदेशः भवति। आदेशं कृत्वा एव अङ्गकार्यं करणीयम्। आदेशः तु अन्तरङ्गत्वात् अन्तरङ्गकार्यं कृत्वा एव बहिरङ्गकार्यम् अङ्गकार्यं करणीयम्। अतः ऋच् इति ऋकारस्य स्थाने ऋधातोः स्थाने ऋच् आदेशं कृत्वा, अत्र यद्यपि शप् इति सार्वधातुक प्रत्ययः अस्ति तथापि अन्तिमवर्णः न तु इक् वर्णः, उपधावर्णः न तु रस्व इक् वर्णः, अतः अङ्गकारे न भवति। केवलं ऋच् प्लस् शप् योजनम् एव भवति, कृत्वा ऋच्यति इति रूपम्। निजन्तरूपे ऋ प्लस् निच्, तत्र यथा मया उक्तम् इदानीम् अत्र नित् ङित् विषये, तत्र निच् प्रत्यये परे अत्र विशेष नियमः अस्ति। पुक् आगमः भवति। पुक् आगमं कृत्वा, पुक् आगमः तु अन्तरङ्गकार्यम्, आगमः तद्गुणीभूताः भवन्ति। आगमं कृत्वा अनन्तरम् अङ्गकार्यं करणीयम्। अङ्गकार्यम् अत्र आगमं कृत्वा अत्र ऋकारः पूर्वम् अन्तिमे वर्तते, किन्तु इदानीम् उपधा रूपेण वर्तते। अतः उपधा इक् वर्णस्य ऋकारः तु इक् वर्णः, तस्य गुणादेशं कृत्वा अर्प् इति भवति। अर्प् प्लस् इ अर्पि, अर्पि इति नूतन धातुः, सनाद्यन्ताः धातवः सूत्रेण नूतन धातु, तत्तु भवादिगणे वर्तते एव इति मन्तव्यं। तेन शप् प्रत्ययः भवति। शप् प्रत्ययं कृत्वा अर्पि अर्पे अर्पे अर्पयति इति रूपम्। अवगम्यते गणेश महोदय? सर्वे पार्वती जी? आं महोदय, इदानीम् अवगतम्। अर्पयति इति रूपम्। इदानीं सम्यक् पाठं पश्यामः।
एकादश पाठः बकस्य बकः इति कः कः अर्थः बकः क्रेन् क्रेन् बकस्य प्रतिकारः रिवेञ्ज् सकलं सर्वदुःखानाम् अप्रतीकार पूर्वकं प्रतीकारः प्रतीकारः रिवेञ्ज् बकस्य प्रतीकारः समासं कृत्वा बकप्रतीकारः अपि वक्तुं शक्यते बकस्य प्रतीकारः बकप्रतीकारः अस्मिन् पाठे अव्ययाः सन्ति अतः प्रयोगः इति दत्तः अस्ति गिरीश महोदय भवान् पठित्वा अनन्तरं किम् अस्ति इति न अदृष्ट्वा वक्तव्यं पठतु महोदय एकस्मिन् वने शृगालः बकः च निवसतः स्म। सम्यक् निवसतः स्म वदतु तयोः मित्रता आसीत्। एकदा प्रातः शृगालः बकम् अवदत्, मित्र, श्वः त्वं मया सह भोजनं कुरु। शृगालस्य निमन्त्रणेन बकः प्रसन्नः अभवत्। अग्रिमे दिने सः भोजनाय शृगालस्य निवासं गच्छति। न तु प्रथम अनुच्छेदः एव एकनिमिषं प्रथम अनुच्छेदः एव तत्र एतत् नास्ति एतत् वा अत्र एतदपि नास्ति कुत्र अस्ति भवान् वदतु एकनिमिषम् किमस्ति किं तः अस्ति वदतु एकस्मिन् वने शृगालः अस्ति, बका अपि अस्ति, मित्रता अस्ति तयोः मध्ये मित्रः अस्ति। मित्रता अस्ति। मित्रता इति रिलेशन्शिप् फ्रेंडशिप् मित्रस्य भावः मित्रभावं तयोः मध्ये वक्तुं शक्यते मित्रभावः अस्ति इति मित्रता इत्युक्ते मित्रभावः मित्रत्वम् अथवा अहं वर्तमानकाले वदतु वर्तमाने एव वदतु लट्लकारे एव वदतु लट्लकारे मित्रता अस्ति। एकस्मिन् दिने शृगालः वदति, मित्र आमन्त्रणं ददाति, आगच्छतु अद्य मम गृहे आगच्छतु इति। तत् सृष्ट्वा बकः प्रसन्नः अभवत् किल सन्तुष्टः अत्र पश्यतु एकस्मिन् वने शृगालः बकः च निवसतः स्म। अत्र भूते अर्थे एव अस्ति निवसत्, किन्तु निवसतः इति लट् रूपं प्रयुज्य स्म इति तस्यापि तेन सह उक्तः, अतः लङ् भूते अर्थे उक्तः अस्ति निवसतः स्म इत्युक्ते भूतकाले लङ्लकाररूपं किं भवति? अनिवसत् नाट् अनिवसत्, नि इति उपसर्ग अनन्तरमेव भवति, अट्टागमं कृत्वा एव भवति। न्यवसताम् इति द्विवचनं किल, न्यवसत् न्यवसताम् न्यवसन् न्यवसताम् इति। अथवा
निष्ठाप्रत्ययं प्रयुज्य नीपूर्वक वस्धातोः तवतु प्रत्यय तर्हि वस्धातोः रूपम् उष् भवति। उषितवान् नी इति पूर्वम् अस्ति, न्युषितवान् न्युषितवन्तौ भवति। युषितवान् नीपूर्वक वस्धातोः रूपम् उष् उषित् उषित् उषितवत् इति प्रातिपदिकम्। उषितवान् उषितवन्तौ उषितवन्तः। कति जनाः अत्र बकः त्रिकालः इति द्वे जने जनौ अथवा जनौ, अतः उषितवन्तौ त्रिकालः बकः च उषितवन्तौ। नी पूर्वकमस्ति, अतः नी प्लस् टु न्यु न्युषितवन्तौ। कुत्र? वने। वने इति अधिकरण वन अधिकरणम्, अतः वने सप्तमी विभक्तौ अस्ति। एकस्मिन् वने इति काल अधिकरणं, देश अधिकरणम्, एकस्मिन् इति काल अधिकरणं। कदा? एकस्मिन्। एकस्मिन् काले। क्षम्यतां सारी, एकस्मिन् इति तत्तु विशेषरूपेण वर्तते। क्षम्यतां, मया चिन्तं एकदा इति। क्षम्यताम्, एकदा इति अव्ययं तदपि काल अधिकरणं, किन्तु एकदा इति अव्ययरूपेण वर्तते। किन्तु अत्र एकस्मिन् एकस्मिन् इति विशेषणरूपेण वर्तते। वने इति पदस्य विशेषणरूपेण वर्तते। एकस्मिन् वने अधिकरणमेव, अधिकरणकारकम्। अधिकरणकारकत्वात् सप्तमी विभक्तिः एकस्मिन् वने। निवसतः in a forest, in some forest. शिगालः बकः च निवसताम् अथवा निवसतः। तयोः मित्रता आसीत्। तयोः इति तयोः मध्ये, तयोः मित्रता आसीत्। मित्रता ता इति मया उक्तं पूर्वम् अपि। ता इति तस्य भावः तलौ सूत्रे ता भवति। तदिता स्टेटस् ऑफ बीइंग। यथा घटत्वं पटुत्वम् इति त्वाप्रत्ययं योजयित्वा तस्य भावः अर्थे भवति। तद्वदेव तल् इति एकः स्त्रीलिङ्गप्रत्ययः अस्ति। तद् योजयित्वा मित्रता, पटुता, घटता रूपं, द स्टेटस् ऑफ बीइंग, तदेव अर्थः। तस्य भावः, मित्रस्य भावः, अथवा तयोः मध्ये मित्रस्य, तयोः मित्रस्य भावः। तयोः इत्युक्ते तयोः मध्ये का विभक्तिः? तयोः वदतु। तयोः षष्ठी तयोः ऑफ दम द्विवचनं। षष्ठी वा सप्तमी वा? षष्ठी। षष्ठी वा सप्तमी वा? कथं कथं निर्णेतुं शक्यते षष्ठी अथवा सप्तमी इति? रूपं तु समानमेव। षष्ठी द्विवचनं, सप्तमी द्विवचनं, तयोः एव। कथं षष्टिः भवति? भवति वदतु कथम्? अत्र सम्बन्धः अस्ति, सम्बन्धरूप अस्ति। सम्बन्धरूपं, देयर फ्रेंडशिप वाज देयर। सम्यक्, सम्बन्धः अस्ति, अतः एव तयोः। इदानीं पश्यतु, तत्र क्रियापदं किम्? तथा आसीत्। आसीत्। मित्रता पदस्य का विभक्तिः? एक प्रथमा विभक्ति एकवचनं। प्रथमा विभक्ति। का आसीत्? मित्रता आसीत्। मित्रता आसीत्। कयोः? तयोः, बकशिगालयोः। अतः षष्टिः एव। क्रिया का आसीत्? मित्रता आसीत्। कयोः आसीत्? कयोः मित्रता आसीत्। कयोः आसीत्? तयोः इति प्रश्नः तु मित्रता पदेन एव सम्बन्धः अस्ति किल, न तु क्रियापदस्य। अतः षष्टिः एव इति, षष्ठी विभक्तिः एव, न तु सप्तमी। यदि सप्तमी विभक्तिः भवति तर्हि प्रश्नः एतावत् भवति, कुत्र भवति इति। अत्र सप्तमी विभक्ति चेत् अधिकरणकारकं भवति। अधिकरणं कारकम् अन्य अथवा सप्तमी
विभक्तौ एव यदि निमित्तसप्तमी अपि अस्ति तदपि सप्तमी किल, निमित्तसप्तमी परसप्तमी, किन्तु अत्र निमित्तसप्तमी न भवति, परसप्तमी न भवति, सतिसप्तमी न भवति, सप्तमी तु सप्तमी अस्ति। अधिकरणकारकं यदि कारकदृष्ट्या अधिकारणकारकम् एव भवितुम् अर्हति, तत्रापि क्रियापदेन तस्य सम्बन्धः नास्ति, अतः षष्ठी सप्तमी विभक्ति भवितुं न अर्हति कारकदृष्ट्या, अतः षष्ठी विभक्ति एव सम्बन्धषष्टिः एव तयोः इति षष्ठी विभक्ति एव, अत्र विभक्तिः न तु कारकविभक्तिः, षष्ठी विभक्तिः। कारकविभक्ति चेत् प्रश्नं कृत्वा एव वक्तुं शक्यते, कुत्र तयोः इति। यदा रामः वने वसति, कुत्र वसति? वने, वन इति अधिकरणकत्वात् अधिकरणकारकत्वात् अत्र सप्तमी विभक्ति भवति किल। यदा पूर्ववाक्ये एव कुत्र वसतः निवसतः स्म शकः बकः, वने, वने। वन इति अधिकरणकारक। एतावदेव अत्रापि, अत्र कुत्र इति प्रश्नं कर्तुं न शक्यते किल, अतः तयोः इति सम्बन्धः एव, सम्बन्धषष्टि। तयोः मध्ये, बकशृगालयोः मध्ये का आसीत्, पश्यतु, का आसीत् इति क्रियापदं प्रयुज्य मम प्रश्नः अस्ति। का आसीत्, मित्रता अस्ति, कयोः मित्रता, कयोः मित्रता एव, क्रियापदेन सम्बन्धः नास्ति, कयोः इति मित्रतापदेन एव सम्बन्धः अस्ति, अतः षष्ठी विभक्ति। यथा दशरथस्य पुत्रः रामः वनं गच्छति, दशरथस्य तथा गच्छति पदयोः सम्बन्धः अस्ति वा? नास्ति। तस्य पुत्रः रामः दशरथस्य पुत्रः, अतः एव षष्ठी विभक्तिः। षष्ठी विभक्तिः वयं जानीमः, तत् कारकं न भवति किल, किन्तु तत्रापि अस्ति कर्मणि षष्ठी कर्तरि षष्ठी, किन्तु सामान्यतया कारकं न भवति षष्ठी विभक्तिः। अवगच्छति महोदय? तदेव, अतः षष्टिः एव इति निर्णेतुं, सम्यक् निर्णेतुं शक्यते, तयोः इति षष्ठी विभक्तिः एव, न तु सप्तमी। सुशीला जी, अंडरस्टैंड? Yes, ji. Yes. Yes, important. एकः प्रश्नः अस्ति वा, वदतु। एकः प्रश्नः अस्ति, मित्रता इति स्त्रीलिङ्गरूपं स्त्रीलिङ्गरूपं प्रयुज्यं भावः एव किल, कोऽपि किमपि लिङ्गं भवतु, का समस्या? मित्रत्वं मित्रता, शृगालः बकः पुल्लिङ्ग एव अस्ति, मित्रता। एतद् वदतु, भवत्याः नासिकायाः लिङ्गं किं? भवती तु स्त्रीलिङ्गः, किन्तु ओके, भवत्याः केशः, भवतः केशस्य लिङ्गं किं? पुल्लिङ्गः किल। मम नासिकाया, ममापि नासिका अस्ति, भवत्याः अपि नासिका अस्ति, मम नासिका स्त्रीलिङ्ग। यदि अहं तु पुल्लिङ्गः, कथं नासिका, मम नासिका स्त्रीलिङ्गः भवति? तद्वदेव अत्रापि तयोः मध्ये मित्रत्वम् अस्ति। यदि नियमः अस्ति वा एतदपि पुल्लिङ्गे एव भवनीयम् इति? नास्ति किल। मित्रता इति तयोः मध्ये मित्रस्य फ्रेंडशिप। अतः भवती वदतु, फ्रेंडशिप आङ्ग्लभाषायां किं लिङ्गं? फ्रेंडशिप। नो जेंडर। अत्र किन्तु संस्कृतभाषायां लिङ्गम् अस्ति एव, मित्रता इति आकारान्त स्त्रीलिङ्गः। किमर्थं? तल् इति प्रत्ययं योजयित्वा द्वे रूपम् अस्ति, तल् इति रूपेण तत्र स्त्रीलिङ्गः प्रत्ययः एव प्रयुज्यते तत्र, मित्रता इति। Understand? What connection is there between this and that? Shigala and Bakaha स्तः तत्र तयोः मित्रता तु तस्य मित्रतः will be for pulling and mitrata for I was thinking like कल्पना एव। मित्रता इति रूपं कथं भवति इति मया उक्तं पूर्वं। मित्रता तल् प्रत्ययः भवति, तत्तु स्त्रीलिङ्गे एव प्रयुज्यते। मित्रता अनन्तरं टाप् प्रत्ययं योजयित्वा मित्रता इति।
तत्तु स्त्रीलिङ्गे एव प्रयुज्यते, तस्य पुल्लिङ्गरूपं नास्ति, तस्य भावः इति अन्य प्रत्ययः अस्ति, किन्तु त्वा तल् प्रत्ययं योजयित्वा तल् प्रत्ययं भवति चेत् स्त्रीलिङ्गे एव भवति तस्य रूपं। Oh. त्वप्रत्ययं योजयित्वा तत्र मित्रत्वं भवति, तत्तु नपुंसकलिङ्गे एव भवति Mhm. इति नियमः अस्ति। अतः Always किमपि लिङ्गं nityam भवतु, means किमपि लिङ्गं तत्र तत्र nityam strilinga rupam. Oh, नित्यं एतत्तु स्त्रीलिङ्गरूपं। तल् प्रत्ययं तस्य योजयित्वा भावः तलम् इति सूत्रे तल् प्रत्ययः यदा भवति तर्हि स्त्रीलिङ्गे एव तस्य रूपं भवति Oh, okay. इति नियमः। मित्रता एव। यदि त्वं प्रत्ययः प्रयुज्यते तर्हि मित्रत्वम् इति नपुंसकलिङ्गे एव भवति मित्रता। अवगच्छामि। तयोर्मध्ये तत्र तेषां लिङ्गानि कोऽपि सम्बन्धः नास्ति। अवगम्यते? अवगम्। एकदा प्रातः शृगालः बकम् अवदत् गणेश महोदय अवदत् अत्र निष्ठा प्रत्ययरूपं एकं कार्यं भवान् अवदत् एतत् उदितवत् पुनः एकवारं पठतु। यत्र क्रियापदम् अस्ति भूतकाले तस्मिन् स्थाने निष्ठाप्रत्ययं प्रयुज्य वदतु। एकस्मिन् वने शृगालः बकः च निवसतः स्म। निवसत निष्ठाप्रत्यय स्म। निवसतः निष्ठाप्रत्यय निवसत् बस् इति धातुः नि इति उपसर्गः। बस् धातोः निष्ठारूपं वदतु। मया उक्तं किल उषितवान् इति। उषितवत् नि उपसर्गः। न्युसितवत् निषितवत् न्युसितवत् न्युसितवान्। अत्र द्विवचनं न्युसितवान् न्युसितवन्तौ न्युसितवन्तौ निषितवन्तौ न्युसितवन्तः न्युसितवन्तौ। वदतु। तयोः मध्ये मित्रता आसीत्। आसीत् निष्ठारूपं कः धातुः? अस् धातुः रूपं लङ् रूपम् आसीत् आस्ताम् आसन्न। निष्ठाप्रत्ययरूपं मित्रता गोपी भूतवान्। वेरी गुड। तयोः मध्ये मित्रता भूता श्रीलिङ्गे। भूता किमर्थं श्रीलिङ्गे? मित्रता अस्ति। मित्रता स्त्रीलिङ्ग। तयोः मध्ये तयोः मित्रता भूता प्लस निष्ठा प्रत्ययः महोदय। प्रत्ययः तावत् अत्र अस्धातोः स्थाने भू आदेशः भवति। अस्तेर्भू सूत्रेण आदधातुके प्रत्यये परे मित्रता भूता इति स्त्रीलिङ्गे किल। मित्रता भूता किमर्थं? भूता स्त्रीलिङ्गे मित्रता अस्ति अतः भूता। मित्रत्वं भूतं। तयोः मध्ये मित्रत्वं भूतं। पठतु महोदय। एकदा प्रातः शृगालः बकम् अवदत् वद् धातोः निष्ठारूपम् उदित् पृच्छत् उदितवन्तः उदितवान् उदितवत् न उत्तवान् तु वच् धातोः रूपं। वद् धातोः तु उदितवान् एव भवति। उदितवान् उभयोः सम्प्रसारणं भवति।
वच् धातोः अपि सम्प्रसारणम् उक्तवान् इति वद् धातोः अपि सम्प्रसारणं कृत्वा उदितवान् कः उदितवान् शृगालः एकवचनमेव पठतु महोदय मित्र श्वः त्वं मया सह भोजनं कुरु कुरु इति लट्लकाररूपं कुरु तत्तु तत्र किमपि परिवर्तनं न करणीयं न भवति शृगालस्य क्रियतु क्रियतु can't say. क्रियतु No, क्रियतु इति क्रियते कोऽपि पदं okay, नास्ति क्रियते okay. यदि भवती कर्मणि वक्तुम् इच्छति तर्हि वक्तुं तर्हि तस्य प्रयोगः भवति कर्मणि प्रयोगः अत्र कर्तरि प्रयोगे अस्ति महोदय कर्मणि प्रयोगे तस्य परिवर्तनं क्रियताम् कर्मणि प्रयोगे श्वः त्वं मया सह भोजनं कुरु इति अस्ति कर्तरि प्रयोगे कर्मणि प्रयोगे परिवर्तनं कृत्वा श्वः त्वं न त्वं त्वं कुरु इति कर्तरि त्वया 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 मया मया सह त्वया मया सह भोजनं भोजनं कुर्यते कुर्यते न तु कुर्यते லாங்குவேஜ் போய்டும் போல இருக்கு कुर्यते just the visa kru will come kri क्रियते लट्लकार कुरु लोट तो क्रियता ओके இல்லாத பதத்தெல்லாம் வந்து யூஸ் பண்றோம் போல இருக்கு you will develop one language श्वः त्वया त्वं कुरु is there त्वया क्रियताम् simple मया सह will remain as it is भोजनं कर्म anyway it is नपुंसकलिंग so prathama and vidya rupam same only त्वया मया सह भोजनं क्रियताम् सिंपल मया सह किमर्थं तस्य परिवर्तनं न भवति मया इति किमर्थं तृतीया विभक्तौ अस्ति सः अस्ति उपपद विभक्तिः अप्रधानकर्ता सः इति पदम् अस्ति वाक्ये तेन अस्मत् शब्दस्य तृतीया विभक्तिः अप्रधानकर्ता कर्तृकत्वात् तस्य तृतीया विभक्तिः प्रधानकर्ता तु त्वमेव त्वं कुरु त्वया क्रियताम् त्वं कुरु यू डू त्वया क्रियताम् डन इट बाय यू व्हाट किं भोजनं मया सह एव यथा अस्ति तथा एव वर्तते त्वया क्रियताम् त्वया पठ्यताम् भवता पठ्यताम् गणेश महोदय भवता पठ्यताम् भवान् पठतु भवता पठ्यताम् इति तद्वत् एव त्वं कुरु त्वया कुर्यते रैट् क्रियताम् इति यस् महोदय पठतु शृगालस्य निमन्त्रणेन बकः प्रसन्नः अभवत् इस् इक्वल् टु भूतः अपि वक्तुं शक्यते भूतवान् बकः प्रसन्नः भूतवान् बकः अपि अत्र वदतु प्रसन्नः का विभक्तिः एकवचनं प्रथमाविभक्ति एकवचनं बकः अपि प्रथमाविभक्ति बकः विशेषणं न तु विशेषणं किन्तु सब्जेक्टिव् काम्प्लिमेण्ट् सब्जेक्टिव् बकः प्रसन्नः अभवत् बकः became happy तुष्टः अभवत् subjective compliment why I am saying this the visheshanam then the gender must what gender vibhakti and yatlingam yatvachanam ya vibhaktihi समानरूपं यथा विशेषस्य तथा विशेषणस्यापि right yes किन्तु subjective compliment इत्युक्ते तत्र न आवश्यकं यथा विद्याधनं भवति विद्या
धनं भवति। विद्या स्त्रीलिङ्ग, धनं नपुंसकलिङ्ग। तदपि विद्या अपि प्रथमा एकवचनं, धनमपि प्रथमा एकवचनं। धनं विशेषणं वा न, सब्जेक्टिव् काम्प्लिमेण्ट्। अंडर्स्टाण्ड्? यथा तत्र अत्रापि बकः प्रसन्नः अभवत् इति सब्जेक्टिव् काम्प्लिमेण्ट्, सब्जेक्ट् प्रेडिकेट्। अतः प्रसन्नः अभवत्, प्रसन्ना अभवत्, लिङ्गपरिवर्तनं, तत्र कापि समस्या नास्ति। तत्र निमन्त्रेण का विभक्तिः, कीदृशा विभक्तिः? तृतीया विभक्ति एकवचनं। कीदृशा महोदय? निमन्त्रणेन हेतु तृतीया। शृगालस्य by the invitation, this is a hetu for the baka to become happy, right? हेतु तृतीया, हेतु तृतीया। तत्तु कर्तरि, तत्तु कर्ता, तत्तु अन्य। निमन्त्रेण, कस्य निमन्त्रेण? कस्य निमन्त्रेण? शृगालस्य। शृगालस्य धातोः क्रियापदेन कोऽपि सम्बन्धः नास्ति, केवलं निमन्त्रेण। अतः एव प्रश्नः अस्ति कस्य निमन्त्रणेन, अतः षष्ठी विभक्तिः। सम्यक्। इदानीं पार्वतीजी भवती पठतु द्वितीय अनुच्छेदः। अग्रिमे दिने सः भोजनाय शृगालस्य निवासं गच्छति। कुटिलस्वभावः शृगालः स्थाल्यां बकाय क्षीरोदनं यच्छति। बकं वदति च, मित्र, अस्मिन् पात्रे आवाम् अधुना सह एव खादावः। भोजनकाले बकस्य चञ्चुः स्थालीतः भोजनग्रहणे समर्था न भवति। अतः बकः केवलं क्षीरोदनं पश्यति। शृगालः तु सर्वं क्षीरोदनम् अभक्षयत्। भवती वदतु। शृगालः बकम् आह्वयति स्वगृहं। शृगालस्य गृहं बकः गतवान्। तदा शृगालः एकस्मिन् कुम्भे स्थाल्यां शृगालः एतस्यां स्थाल्यां न तु एकस्मिन्, भवती उक्तवती एकस्मिन्। एतस्मिन् न आगच्छति अत्र। एकस्यां थाल्यां भोजनं क्षीरोदनं ददाति। ततः आवां समानकाले एव भोजनं कुर्मः इति वदति। कः वदति? शृगालः वदति। किमर्थं चेत् सः कुटिलस्वभावतः एतत् वदति। तदा चञ्चुः, बकस्य चञ्चुः लम्बः आसीत्। अतः सः क्षीरोदनं खादितुं न समर्थः। अतः तिष्ठन् आसीत्। बकः दीर्घः अस्ति, अतः तेन चञ्चुवा भोजनं ग्रहीतुं न शक्यते। तस्य चञ्चु इति स्त्रीलिङ्गशब्दः। चञ्चुवा भोजनस्य ग्रहणं कर्तुं न शक्यते। शक्नोति, अथवा बकः न शक्नोति, अथवा बकेन न शक्यते। किमर्थं? बकः तु दीर्घः अस्ति किल। बकस्य चञ्चु बहु दीर्घः
न न बकस्य तेन तत् तद् न कारणं बकः स्थित्वा एव खादति न तु उपविश्य किल बकः स्थित्वा एव खादति किल अत्र चञ्च्वा कापि समस्या नास्ति बकः दीर्घः अस्ति स्थित्वा एव खादति अतः तेन चञ्च्वा भोजनस्य ग्रहणं कर्तुं न शक्यते किन्तु शृगालः उपविश्य तेन खादितुं शक्यते किल उपविश्य भोजनं सम्यक् खादति स्म किन्तु बकः लम्बः आसीत् इति कारणेन सः खादितुं न शक्नोत् न अशक्नोत् अशक्नोत् yes अग्रिमे दिने भूते वा अथवा भूते अनिष्टाप्रत्ययं प्रयुज्य वदतु अग्रिमे दिने भोजनाय प्रथमं एक वाक्यं पश्यामः अनन्तरं वदतु एकैकं वाक्यं पश्यामः पठतु भवती अग्रिमे दिने सः भोजनाय शृगालस्य निवासं गच्छति अग्रिमे दिने एकनिमिषम् अहं प्रश्नं पृच्छामि कोऽपि वदतु कः गच्छति कोऽपि कृपया अन्म्यूट् कृत्वा वदतु गणेश महोदय अपि कः गच्छति बकः वाक्ये सः अस्ति ओके सः गच्छति कुत्र गच्छति शृगालस्य गृहं निवासं गच्छति केवलमेव वदतु निवासं गच्छति कस्य निवासं कस्य गृहं निवासं शृगालस्य गमनक्रियायाः सम्बन्धः नास्ति शृगालस्य निवासपदस्य एव सम्बन्धः अस्ति अतः कस्य गृहं कस्य निवासं शृगालस्य गृहं कदा अग्रिमे दिने काल अधिकरणं नेक्स्ट डे अग्रिमे दिने पठतु पार्वती कुटिलस्वभावः अभि गच्छति भूतकाले भूतकाले ओके वदतु भूतकाले भूतकाले गच्छति स्म इति वक्तुं शक्यते अथवा गतवान् इति क्तवतु प्रत्ययं प्रयुज्य गतवान् इति अथवा गच्छति स्म अगच्छत् कर्मणि तदपि वदतु कर्मणि सम्यक् अगम्यत् न गम्यते ओके गम्यते प्रथम लट्लकारे एव गम्यते कः केन गम्यते शृगाले बकेन गम्यते तेन गम्यते अस्ति सः कुत्र शृगालस्य निवासः शृगालस्य निवासः तत्तु कर्म कर्मणि प्रयोगे प्रथमा विभक्तिः भवति तेन शृगालस्य निवासः गम्यते किल निवासः न तु निवासं निवासः इति पुल्लिङ्गः एव निवासः निवासो निवासः निवासम् इति निवासः तेन शृगालस्य निवासः गम्यते अग्रिमे दिने भोजनाय तद् यथा भवति तदेव भवति तद्वदेव पठतु कुटिलस्य कुटिलस्वभावः शृगालः स्थाल्यां बकाय क्षीरोदनं यच्छति वदतु अत्र प्रश्नं पृच्छामि कः यच्छति शृगालः यच्छति कोऽपि कीदृशः शृगालः कुटिलस्वभावः कुटिलस्वभावः विशेषणम् अतः विशेषानुसारेण वर्तते किं यच्छति शृगालः क्षीरोदनं कस्मै यच्छति बकाय यच्छति दा अस्ति क्षीरोदनं बकाय क्षीरोदनम् इति कर्म तु बकार्थम् अतः एव बक सम्प्रदानं भवति सम्प्रदानकारकत्वात् चतुर्थी क्षीरोदनं ददाति कुत्र क्षीरोदनं ददाति अथवा कस्यां क्षीरोदनं यच्छति शृगालः ताल्याम् इति अधिकरण कुत्र कस्मिन् पात्रे इदानीं भवती वदतु पार्वती लङ् रूपं निष्ठारूपं
निष्ठारूपं यच्छति यच्छति स्म आर इति यच्छति स्म दत्तवान् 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 क्षीरोदनं दत्तवान् अथवा अयच्छत् लङ् रूपे कर्मणि प्रयोगे कुटिलस्वभावेन क्रियापदं वदतु कर्मणि क्रियापदं यच्छति क्षीरोदनं दीयते दीयते यच्छति दीयते दीयते अत्रापि एकं विषयं वदामि कृपया पश्यतु आकारान्त धातोः कर्मणि रूपं पश्यतु आकारस्य ईकारः आदेशः भवति यथा दा धा भा द एता अत्र धातवः अस्ति किल यदि कर्मणि प्रयोगे यत् प्रत्ययः भवति तदा किं भवति आकारस्य स्थाने ईकारः आदेशः दा इति दीयते धीयते भीयते मीयते स्थीयते एतावत् गै धातुः अपि गै इति धातुः तस्य गा भवति गा कृत्वा गीयते पा इति धातुः पीयते हा धातुः ईयते किल आकारान्त धातोः ईकार आदेशः भवति तेन पीयते अत्र दीयते इति रूपम् दीयते क्रियापदं दीयते केन शृगालेन कुटिलस्वभावेन शृगालेन दीयते कः अथवा किं दीयते क्षीरोदनं दीयते क्षीरोदनं दीयते स्थाल्यां बकाय तत्तु भवति एव समानं सो कुटिलस्वभावेन शृगालेन बकाय स्थाल्यां बकाय क्षीरोदनं नपुंसकलिङ्ग ओन्ली क्षीरोदनं दीयते बकः only you have to say no बकाय बकः तत्तु सम्प्रदानस्य कापि किमपि परिवर्तनं न भवति किल कर्ता तृतीया विभक्तौ भवति कर्म प्रथमा विभक्तौ क्षीरोदनं दीयते अथवा क्षीरोदनं दत्तम् इति निष्ठाप्रत्ययं प्रयुज्य भूते अर्थे दत्तं सम्यक् अन्यवाक्यं भवति बकं वदति च मित्र अस्मिन् पात्रे आवाम् अधुना सहैव खादावः कः वदति शृगालः वदति कं वदति बकं वदति अत्र कर्ता नास्ति किन्तु कर्ता वदति इति क्रियापदेन ज्ञातुं शक्यते कः वदति इति शृगालः बकं वदति बकं कर्म अतः द्वितीया विभक्तिः किं वदति मित्र अस्मिन् पात्रे आवाम् अधुना सः एव खादावः अतः आवाम् खादावः सः एव इति टुगेदर् अत्र सहैव इति टुगेदर् यथा सहना भवतु तथैव सहैव सः न भवतु सः नौ अवतु सः ईश्वरः नौ बोत् आफ् अस् सहैव इति खादावः कुत्र अस्मिन् पात्रे पार्वतीजी कर्मणि प्रयोगे परिवर्तनं कृत्वा वदतु यत् उक्तमस्ति तदेव ओके तदपि वक्तुं शक्यते वदतु मित्र अस्मिन् पात्रे आवाम् अधुना सहैव खादावः इति बकेन शृगालः बकेन शृगालेन बकः उष्यते उद्यते बकः उद्यते बक इस् टोल्ड बै हूम बै शृगाल यत् उक्तं तदपि परिवर्तनं क्रियताम् शृगालेन बकः उद्यते यत् उक्तं तदपि मित्र अस्मिन् पात्रे आवाम् अधुना सहैव खादावः एतत्तु समानमेव अस्ति न तस्यापि परिवर्तनं कर्तुं शक्यते किल कर्मणि प्रयोगे
Then indirect speech we have to. हे मित्र मित्र संबोधना प्रथमा एव अस्मिन् पात्रे आवां means आवाभ्याम् आवाभ्याम् अधुना सह एव खादावः खाद्यतः खाद्यावहै कथं खाद्यावहै भवति खाद्यते खाद्यते सिम्पल् बहु आवाभ्यां खाद्यते भोजनम् एकवचनम् एव न खाद्यते एव खाद्यते कर्मणि प्रयोगे कर्तु अनुसारं न भवति कर्म अनुसारं कर्म अस्ति वा यद्यपि नास्ति किन्तु यदि अस्ति यदि नास्ति चेदपि प्रथमा विभक्तौ एव भवति खाद्यते एव भवति किन्तु कर्म अत्र अवगन्तुं शक्यते भोजनम् अस्ति एव भोजनं खाद्यते काभ्याम् आवाभ्याम् कुत्र अस्मिन् पात्रे अधुना अव्ययम् भोजनकाले बकस्य चञ्चुः स्थालीतः भोजनग्रहणे समर्था न भवति ओके न भवति का न भवति चञ्चुः समर्था न भवति नॉट केपेबल समर्था न भवति मम प्रश्नः का न भवति समर्था न भवति समर्था न भवति कस्य समर्था न भवति न क्षम्यतां न तु कस्य का समर्था न भवति कः चञ्चु का समर्था न भवति बकस्य चञ्चुः समर्था न भवति चञ्चुः न समर्था भवति कस्य चञ्चुः बकस्य चञ्चुः कुतः स्थालीतः समर्था स्थालीतः किमर्थं भोजनग्रहणे किमर्थं फॉर व्हाट कस्यार्थं भोजनग्रहणे किं कर्तुम् अथवा किं कर्तुं भोजनग्रहणे भोजनग्रहणे इति तत् सप्तमी विभक्तौ अस्ति in grasping the meal taking the meal so vishesaptami grahanaartham we can vishesaptami that is why I asked this kasmin vishaye samartha न भवति okay kasmin विषये समर्था न भवति भोजनग्रहणे बकस्य चञ्चुः स्थालीतः भोजनग्रहणे समर्था न भवति स्थालीतः इति का विभक्तिः स्थालीतः पंचमी विभक्ति पंचमी अर्थे from the स्थाली कस्मात् अथवा कुतः चञ्चुः भोजनग्रहणे समर्था न भवति स्थालीतः भोजनग्रहणे समर्था न भवति भोजनग्रहण इति विषयसप्तमी ग्रहणे इति विषयसप्तमी अतः कस्मिन् विषये समर्था न भवति भोजनग्रहणे कदा भोजनकाले कालाधिकरणं भवति परिवर्तनं भवति इति क्रियापदम् अस्ति भूयते लङ्लकारे अनन्तरं कर्मणि लट्लकारस्य कर्मणि प्रयोगे भूयते इति भवति न भूयते केन अथवा कया कया बकस्य चञ्च्वा बकस्य चञ्च्वा समर्था न भूयते भोजनग्रहणं न भूयते समर्था भोजनग्रहणे भोजनग्रहणे समानमेव स्थालीतः अपि समानमेव भोजनकाले एव यथा अस्ति तदपि भोजनकाले स्थालीतः भोजनग्रहणे बकस्य चञ्च्वा समर्था न भूयते किल लङ्लकारे तु अभवत् एव भवति
अन्यवाक्यम् अतः शृगालः तु सर्वं क्षीरोदनम् न अतः अतः बकः अतः अतः बकः केवलं क्षीरोदनं पश्यति कः शृगालः पश्यति बकः बकः किं पश्यति पश्यति क्षीरोदनं पश्यति केवलम् इति केवलं क्षीरोदनं केवलं केवलमिति अव्ययमेव केवलं केवलं क्षीरोदनं केवलम् इति केवलं पश्यति केवलम् इति अव्ययमेव अतः कर्मकत्वात् नपुंसकलिङ्ग द्विवचनान्तम् इति चिन्तयामि तत्र केवलं only it only sees केवलं केवलम् अव्ययमेव इट इज नॉट कर्म क्रियाविशेषणम् इट् क्रियाविशेषणम् no it's not क्रियाविशेषणं just केवलम् only not it's not connected to क्रियापद okay क्षीरोदनं केवलं पश्यति केवलं पश्यति एव क्षीरोदनं पश्यति सम्यक् भवती वाक्यपरिवर्तनं पश्यति इति क्रियापदम् अस्ति दृश्यते सो केन बकेन केवलं क्षीरोदनं नपुंसकलिङ्गम् अतः प्रथमाविभक्ति अपि क्षीरोदनम् एव सो अतः बकेन केवलं क्षीरोदनं दृश्यते शृगालः तु सर्वं क्षीरोदनम् अभक्षयत् कः अभक्षयत् शृगालः अभक्षयत् किम् अभक्षयत् क्षीरोदनम् अभक्षयत् विशेषणं सर्वं क्षीरोदनम् अभक्षयत् अभक्षयत् इति क्रियापदम् अस्ति लङ्लकारे अपि अस्ति लङ्लकारे अपि अस्ति अतः तस्य रूपं निष्ठारूपम् अभक्षयत कर्मणि प्रयोगे अभक्षयत अभक्ष्यत शृगालेन सर्वं क्षीरोदनम् अभक्ष्यत अथवा भक्षितवान् पूर्ववाक्यमे अपि बकः दृष्टवान् कर्म अपश्यत् अथवा लङ्लकारे अपश्यत् दृष्टवान् अद्य समयः नास्ति एकं कार्यं क्रियताम् प्रथम अनुच्छेद तथा द्वितीय अनुच्छेदः अत्र यानि वाक्यानि सन्ति तेषां परिवर्तनं निष्ठाप्रत्ययं प्रयुज्य क्रियताम् गृहपाठरूपेण निष्ठाप्रत्ययं प्रयुज्य निष्ठाप्रत्यय रूपाणि भाषायां अतीव तस्य प्रयोगः भवति निष्ठाप्रत्ययरूपाणि लङ्लकाररूपं तु कठिनं भवति किल किन्तु निष्ठारूपं सुलभतया वक्तुं शक्यते यथा अहं दृष्टवान् ऐ सॉ अहं दृष्टवान् लङ्लकारे अपश्यत् अपश्यताम् अपश्यन् अपश्यः अपश्यतम् अपश्यत अपश्यन् चिन्तनीयं प्रथमपुरुष एकवचनात् आरभ्य अपश्यम् इति किन्तु निष्ठारूपं दृष्टवान् इति अहं दृष्टवान् तं दृष्टवान् सः दृष्टवान् किन्तु अहम् अपश्यं किल लङ्लकाररूपं तु कठिनं भवति अतः निष्ठाप्रत्ययज्ञानेन सुलभतया वक्तुं शक्यते लिङ्गमस्ति दृष्टवती लिङ्गमस्ति यदि स्त्रीलिङ्गे चेत् दृष्टवती इति वक्तव्यं तत्तु नदी शब्दवत् सुलभम् एव तदपि सुलभमेव तत्रापि कापि क्लिष्टा न भवति लिङ्गमस्ति दृष्टवती दृष्टवत्यौ दृष्टवत्यः गतवर्गस्य गृहपाठं क्रियते वा मया दत्तं किल
अद्य समयः नास्ति, आगामिकक्षायां पश्यामः। एतदेव किल अडाप्शन् आफ् ए सन्? आम् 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 सम्यक् अस्ति। आगामिकक्षायां पश्यामः। अडाप्शन् आफ् ए सन् एतद् गृहपाठरूपेण स्वीक्रियताम्। श्रूशब्दस्य हाँ? श्रूश धातोः सर्वे कर्मणि कर्तरि मध्ये लिखितुं गृहपाठः आसीत्। शुधातु मया दत्तं किल शुधातोः शृणोति शृण्वन्तः तदपि एतदपि अहं प्रेषयामि क्लेवरर् तन्मै। आगामिकक्षायां पश्यामः एतदपि। एकनिमिषम्, इदानीं कक्षां समाप्य ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। मया प्रेषितं अक्षर पश्यतु, तत्र प्रेषितं। कृपया अनुवादः संस्कृते क्रियताम्। धन्यवादः। I opened so many files, but could not do in more. Vibhakti Vallari and some Subhashita lessons, and this also. No time today. Okay, anyway, we'll see next class. You do this two paragraph, right? You just close this and then just try to say in your own words. Practice. आम् सरि। Okay. So it will then be able to say how fast you can say. How fast means, not in terms of speed. I mean, in terms of no gap. I mean, you don't take time to think. You immediately use the Kriya Padam and you construct the sentence properly with no grammatical errors, right? So that is a practice. Then when that comes, the language also develops, right? Develops. So this is, since it's a story, therefore it will be easy. Okay. Dhanyavadah. धन्यवादः। धन्यवादः। धन्यवादः जी। Dhanyavadah.